ఓం మాత్రే నమ అందరికీ అండి సీతారామ ఛానల్కు అందరికీ స్వాగతము ఈరోజు శ్రీ తులసి నామాలను గురించి తెలుసుకుందాము ఈ నామాలను కేవలము కార్తీక మాసంలోనే కాదు ప్రతి నిత్యము పఠించిన సర్వశుభాలు కలుగుతాయట శ్రీ తులసీదేవి షోడశనామాలు ఓ ॐ तुलस्यै नमः ॐ श्रीमहालक्ष्म्यै नमः ॐ विद्याय नमः ॐ अविद्या यशस्विन्यै नमः ॐ धर्मायै नमः ॐ धर्मावनासक्तायै नमः ॐ पद्मिन्यै नमः ओम श्रीयै नमः ओम हरिप्रियायै नमः ओम प्रिय सक्यै नमः ओम देव्यै नमः ओम दिवे नमः ओम भूम्यै नमः ओम अचलायै नमः ओम चंचलायै नमः इति श्री तुलसी देवी षोडशनामावलि समाप्तः ॐ तुलस्यै नमः ॐ श्रीमहालक्ष्म्यै नमः ॐ विद्यायै नमः ॐ अविद्यायै नमः ॐ यशस्विन्यै नमः ॐ धर्मायै नमः ॐ धर्मावनासक्तायै नमः ॐ पद्मिन्यै नमः ॐ श्रिय नमः ॐ हरिप्रियायै नमः ॐ लक्ष्मीप्रियसख्यै नमः ॐ देव्यै नमः ॐ दिवे नमः भूम्यै नमः ॐ अचलायै नमः ॐ चञ्चलायै नमः इति ॐ तुलस्यै नमः ॐ श्रीमहालक्ष्मै नमः ॐ विद्याय नमः ॐ अविद्याय नमः ॐ यशस्विन्यै नमः ॐ धर्मायै नमः ॐ धर्मावनासक्तायै नमः ॐ पद्मिन्यै नमः ॐ श्रिय नमः ॐ हरिप्रियायै नमः लक्ष्मीप्रियसख्यै नमः ॐ देव्यै नमः ॐ दिवे नमः ॐ भूम्यै नमः ॐ अचलायै नमः ॐ चञ्चलायै नमः इति श्रीतुलसीदेवीषोडशनामावलिसमाप्तः